ॐ ॐ ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सकलविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सौन्दर्यलहरी ध्यानश्लोकम्। ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कार गूढार्थ महाविभूत्या ओंकार मर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। ऐङ्कार ह्रीङ्कार ऐङ्कार ह्रीङ्कार रहस्ययुक्त रहस्ययुक्त श्रीङ्कारगूढार्थ श्रीङ्कारगूढार्थ महाविभूत्या महाविभूत्या ओंकारमर्म ओंकारमर्म प्रतिपादिनीभ्यां प्रतिपादिनीभ्यां नमो नमः नमो नमः श्रीगुरुपादुकाभ्यां श्रीगुरुपादुकाभ्याम्। ऐङ्कार ह्रीङ्कार रहस्ययुक्त ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कारगूढार्थमगाविभूत्या श्रीङ्कारगूढार्थमगाविभूत्या ओंकारमर्म प्रतिपादिनीभ्याम् ओंकारमर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कारगूढार्थमगाविभूत्या ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कारगूढार्थमगाविभूत्या ओंकारमर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। ओंकारमर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कारगूढार्थमगाविभूत्या ओंकारमर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कारगूढार्थमगाविभूत्या ओंकारमर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्।